रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यः नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेथ्याय च पूर्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाध्याय च नमः शिष्याय च फेर्याय च नमः सिगत्याय च प्रभाह्याय च नमः हिरण्याय च प्रपथ्याय च नमः किकंशलाय च क्षयणाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्व्याय च गेह्याय च नमः काट्याय च गत्वरेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पाकं सत्याय च रजस्याय च नमः शुष्क्याय च हरिद्याय च नमो लोप्याय चोल्प्याय च नमः भूर्याय च शून्याय च नमः पर्याय च पर्णसिद्ध्याय च नमो पगरमाणाय च भिर्घृते च नमः आख्यरते च प्रख्यरते च नमः वक्यरिकेभ्यो देवानागम्हदयेभ्यो नमः विक्षीणकेभ्यो नमः विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः।